ॐ नीलवर्णाय विद्महे छायामार्तण्डाय धीमहि तन्नः शनिः प्रचोदयात्। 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 ॐ नीलवर्णाय विद्महे
छायामार्तण्डाय धीमहि तन्नः शनिः प्रचोदयात्। ॐ नीलवर्णाय विद्महे छायामार्तण्डाय धीमहि तन्नः शनिः प्रचोदयात्। ॐ नीलवर्णाय विद्महे छायामार्तण्डाय धीमहि तन्नः शनिः प्रचोदयात्। ॐ नीलवर्णाय विद्महे छायामार्तण्डाय धीमहि तन्नः शनिः प्रचोदयात्। ॐ नीलवर्णाय विद्महे छायामार्तण्डाय धीमहि तन्नः शनिः प्रचोदयात्। ॐ नीलवर्णाय विद्महे छायामार्तण्डाय धीमहि तन्नः शनिः प्रचोदयात्। ॐ नीलवर्णाय विद्महे छायामार्तण्डाय धीमहि तन्नः शनिः प्रचोदयात्। ॐ नीलवर्णाय विद्महे छायामार्तण्डाय धीमहि तन्नः शनिः प्रचोदयात्। ॐ नीलवर्णाय विद्महे छायामार्तण्डाय धीमहि तन्नः शनिः प्रचोदयात्। ॐ नीलवर्णाय विद्महे छायामार्तण्डाय धीमहि तन्नः शनिः प्रचोदयात्। ॐ नीलवर्णाय विद्महे छायामार्तण्डाय धीमहि तन्नः शनिः प्रचोदयात्। ॐ नीलवर्णाय विद्महे छायामार्तण्डाय धीमहि तन्नः शनिः प्रचोदयात्। ॐ नीलवर्णाय विद्महे छायामार्तण्डाय धीमहि तन्नः शनिः प्रचोदयात्। ॐ नीलवर्णाय विद्महे छायामार्तण्डाय धीमहि तन्नः शनिः प्रचोदयात्। ॐ नीलवर्णाय विद्महे छायामार्तण्डाय धीमहि तन्नः शनिः प्रचोदयात्। ॐ नीलवर्णाय विद्महे छायामार्तण्डाय धीमहि तन्नः शनिः प्रचोदयात्। ॐ नीलवर्णाय विद्महे छायामार्तण्डाय धीमहि तन्नः शनिः प्रचोदयात्। ॐ नीलवर्णाय विद्महे छायामार्तण्डाय धीमहि तन्नः शनिः प्रचोदयात्। ॐ नीलवर्णाय विद्महे छायामार्तण्डाय धीमहि तन्नः शनिः प्रचोदयात्। ॐ नीलवर्णाय विद्महे छायामार्तण्डाय धीमहि तन्नः शनिः प्रचोदयात्। ॐ नीलवर्णाय विद्महे छायामार्तण्डाय धीमहि तन्नः शनिः प्रचोदयात्। ॐ नीलवर्णाय विद्महे छायामार्तण्डाय धीमहि तन्नः शनिः प्रचोदयात्। ॐ नीलवर्णाय विद्महे छायामार्तण्डाय धीमहि तन्नः शनिः प्रचोदयात्। ॐ नीलवर्णाय विद्महे छायामार्तण्डाय धीमहि तन्नः शनिः प्रचोदयात्। ॐ नीलवर्णाय विद्महे छायामार्तण्डाय धीमहि तन्नः शनिः प्रचोदयात्। ॐ नीलवर्णाय विद्महे छायामार्तण्डाय धीमहि तन्नः शनिः प्रचोदयात्। ॐ नीलवर्णाय विद्महे छायामार्तण्डाय धीमहि तन्नः शनिः प्रचोदयात्। ॐ नीलवर्णाय विद्महे छायामार्तण्डाय धीमहि तन्नः शनिः प्रचोदयात्। ॐ नीलवर्णाय विद्महे छायामार्तण्डाय धीमहि तन्नः शनिः प्रचोदयात्। ॐ नीलवर्णाय विद्महे छायामार्तण्डाय धीमहि
तन्नः शनिः प्रचोदयात्। ॐ नीलवर्णाय विद्महे छायामार्तण्डाय धीमहि तन्नः शनिः प्रचोदयात्। ॐ नीलवर्णाय विद्महे छायामार्तण्डाय धीमहि तन्नः शनिः प्रचोदयात्। ॐ नीलवर्णाय विद्महे छायामार्तण्डाय धीमहि तन्नः शनिः प्रचोदयात्। ॐ नीलवर्णाय विद्महे छायामार्तण्डाय धीमहि तन्नः शनिः प्रचोदयात्। ॐ नीलवर्णाय विद्महे छायामार्तण्डाय धीमहि तन्नः शनिः प्रचोदयात्। ॐ नीलवर्णाय विद्महे छायामार्तण्डाय धीमहि तन्नः शनिः प्रचोदयात्। ॐ नीलवर्णाय विद्महे छायामार्तण्डाय धीमहि तन्नः शनिः प्रचोदयात्। ॐ नीलवर्णाय विद्महे छायामार्तण्डाय धीमहि तन्नः शनिः प्रचोदयात्। ॐ नीलवर्णाय विद्महे छायामार्तण्डाय धीमहि तन्नः शनिः प्रचोदयात्। ॐ नीलवर्णाय विद्महे छायामार्तण्डाय धीमहि तन्नः शनिः प्रचोदयात्। ॐ नीलवर्णाय विद्महे छायामार्तण्डाय धीमहि तन्नः शनिः प्रचोदयात्। ॐ नीलवर्णाय विद्महे छायामार्तण्डाय धीमहि तन्नः शनिः प्रचोदयात्। ॐ नीलवर्णाय विद्महे छायामार्तण्डाय धीमहि तन्नः शनिः प्रचोदयात्। ॐ नीलवर्णाय विद्महे छायामार्तण्डाय धीमहि तन्नः शनिः प्रचोदयात्। ॐ नीलवर्णाय विद्महे छायामार्तण्डाय धीमहि तन्नः शनिः प्रचोदयात्। ॐ नीलवर्णाय विद्महे छायामार्तण्डाय धीमहि तन्नः शनिः प्रचोदयात्। ॐ नीलवर्णाय विद्महे छायामार्तण्डाय धीमहि तन्नः शनिः प्रचोदयात्। ॐ नीलवर्णाय विद्महे छायामार्तण्डाय धीमहि तन्नः शनिः प्रचोदयात्। ॐ नीलवर्णाय विद्महे छायामार्तण्डाय धीमहि तन्नः शनिः प्रचोदयात्। ॐ नीलवर्णाय विद्महे छायामार्तण्डाय धीमहि तन्नः शनिः प्रचोदयात्। ॐ नीलवर्णाय विद्महे छायामार्तण्डाय धीमहि तन्नः शनिः प्रचोदयात्। ॐ नीलवर्णाय विद्महे छायामार्तण्डाय धीमहि तन्नः शनिः प्रचोदयात्। ॐ नीलवर्णाय विद्महे छायामार्तण्डाय धीमहि तन्नः शनिः प्रचोदयात्। ॐ नीलवर्णाय विद्महे छायामार्तण्डाय धीमहि तन्नः शनिः प्रचोदयात्। ॐ नीलवर्णाय विद्महे छायामार्तण्डाय धीमहि तन्नः शनिः प्रचोदयात्। ॐ नीलवर्णाय विद्महे छायामार्तण्डाय धीमहि तन्नः शनिः प्रचोदयात्। ॐ नीलवर्णाय विद्महे छायामार्तण्डाय धीमहि तन्नः शनिः प्रचोदयात्। ॐ नीलवर्णाय विद्महे छायामार्तण्डाय धीमहि तन्नः शनिः प्रचोदयात्। ॐ नीलवर्णाय विद्महे छायामार्तण्डाय धीमहि तन्नः शनिः प्रचोदयात्।
ॐ नीलवर्णाय विद्महे छायामार्तण्डाय धीमहि तन्नः शनिः प्रचोदयात्। ॐ नीलवर्णाय विद्महे छायामार्तण्डाय धीमहि तन्नः शनिः प्रचोदयात्। ॐ नीलवर्णाय विद्महे छायामार्तण्डाय धीमहि तन्नः शनिः प्रचोदयात्। ॐ नीलवर्णाय विद्महे छायामार्तण्डाय धीमहि तन्नः शनिः प्रचोदयात्। ॐ नीलवर्णाय विद्महे छायामार्तण्डाय धीमहि तन्नः शनिः प्रचोदयात्। ॐ नीलवर्णाय विद्महे छायामार्तण्डाय धीमहि तन्नः शनिः प्रचोदयात्। ॐ नीलवर्णाय विद्महे छायामार्तण्डाय धीमहि तन्नः शनिः प्रचोदयात्। ॐ नीलवर्णाय विद्महे छायामार्तण्डाय धीमहि तन्नः शनिः प्रचोदयात्। ॐ नीलवर्णाय विद्महे छायामार्तण्डाय धीमहि तन्नः शनिः प्रचोदयात्। ॐ नीलवर्णाय विद्महे छायामार्तण्डाय धीमहि तन्नः शनिः प्रचोदयात्। ॐ नीलवर्णाय विद्महे छायामार्तण्डाय धीमहि तन्नः शनिः प्रचोदयात्। ॐ नीलवर्णाय विद्महे छायामार्तण्डाय धीमहि तन्नः शनिः प्रचोदयात्। ॐ नीलवर्णाय विद्महे छायामार्तण्डाय धीमहि तन्नः शनिः प्रचोदयात्। ॐ नीलवर्णाय विद्महे छायामार्तण्डाय धीमहि तन्नः शनिः प्रचोदयात्। ॐ नीलवर्णाय विद्महे छायामार्तण्डाय धीमहि तन्नः शनिः प्रचोदयात्। ॐ नीलवर्णाय विद्महे छायामार्तण्डाय धीमहि तन्नः शनिः प्रचोदयात्। ॐ नीलवर्णाय विद्महे छायामार्तण्डाय धीमहि तन्नः शनिः प्रचोदयात्। ॐ नीलवर्णाय विद्महे छायामार्तण्डाय धीमहि तन्नः शनिः प्रचोदयात्। ॐ नीलवर्णाय विद्महे छायामार्तण्डाय धीमहि तन्नः शनिः प्रचोदयात्। ॐ नीलवर्णाय विद्महे छायामार्तण्डाय धीमहि तन्नः शनिः प्रचोदयात्।